अद्यतन विषयः पद्मपुराणमिति। तत्र ब्रह्मश्री ज्ञान सरस्वती बिरुदाञ्चित कन्दाडै रामानुजाचार्य स्वामिनां पवित्र स्मृतौ व्याख्यानमाला इयम् आयोज्यते। भवन्तः जानन्ति यत् आन्ध्रभाषिकराष्ट्रयोः एतेषाम् अत्र भवतां स्वनामधन्यानां माहात्म्यं कियदासीत् इति। एते आचार्याः बहुषु शास्त्रेषु प्रामाणिकज्ञानम् अधिगम्य विशिष्टाद्वैते महान्तं परिश्रमं कृत्वा महताम् आचार्याणां सन्निधौ तां विद्याम् अधिगम्य श्रीभाष्यादि वेदान्तग्रन्थानाम् आन्ध्रव्याख्यानञ्च संसाध्य अचिरादेव दिव्यप्रबन्धनामक नालायरप्रबन्धादिग्रन्थानाम् आन्ध्रव्याख्यानमपि विधाय शारीरिकम् अस्वास्थ्यम् अनुभूयापि महतः ग्रन्थान् प्रकाश्य वैकुण्ठपदं प्राप्तवन्तः। तेषां सर्वदा एकं वाक्यं वर्तते यत् अस्माकम् आचार्याणां महत् यत् अवदानं विद्यते तत्र वयम् अधमरणाः। अस्माकं मनसि तत् सर्वदा तिष्ठतु यत् अस्माकं पूर्वजाः तपस्सम्पन्नाः स्वाध्यायप्रवचनाभ्यां न प्रमदितव्यमिति केवलं वचोमात्रम् अगृहीत्वा स्वाचरणे आनीय समाजस्य कृते एकं नवीनम् उदाहरणं स्वजीवनमेव संस्थापितवन्तः तादृशाः निष्ठावन्तः वेदव्यास महर्षि कालादारभ्य आधुनिककालपर्यन्तम् इयं ऋषिपरम्परा प्रवहति। तत्र बहूनां योगदानम् अस्ति। अस्मिन् प्रसंगे किञ्चित् मनसि आगच्छति यत् तेषां सर्वदा पुराणवाङ्मये कश्चन महान् अभिनिवेशः महती अभिरुचिरासीत्। अतः सर्वदापि पुराणवाङ्मयस्य प्रचारे ते बद्धकटयाः आसन्। विशिष्य विष्णुपुराणं, विष्णुधर्मोत्तरपुराणं, नारदपुराणं, स्कन्दपुराणम् एतेषां पुराणानां भाषानुवादमपि कृतवन्तः। पुराणस्य तु शतशः व्याख्यानानि व्यधुः। तत्र कुरुक्षेत्रे, कनकलक्षेत्रे, प्रभासतीर्थे, तत्र हरिद्वार क्षेत्रे, इतरेषु बहुषु क्षेत्रेषु तेषां भागवतादि व्याख्यानानि बहुधा अभवन्। रामायणस्य व्याख्यानानि सहस्रशः कृतवन्तः। रामायण पट्टाभिषेकमपि शतधा कृतवन्तः। तथा रामायणनिष्ठा, महाभागवतनिष्ठा तथा विष्णुपुराणादि पुराणनिष्ठा इति तेषां महती आसीत्। अतः तेषां महान्तं संकल्पं मनसि निधाय प्रवृत्तं जीवनम् अग्रे कृत्य अस्माकं संस्कृतपरिषदा इयं व्याख्यानमाला संकल्पिता यत् प्राचीनमहर्षीणां महतीं पूतां परम्परां हृदि निधाय जीवनं नीतवतां तेषां पवित्र स्मृतौ एका व्याख्यानमाला आयोजनीया। सा च व्याख्यानमाला महाजनस्य उपकारिणी भवतु इति संकल्पेन संस्कृतपरिषदा इयं व्याख्यानमाला आयोजिता। तथा महान्तः वेदशास्त्रादि संपन्नाश्च अत्र संप्रार्थिताः व्याख्यानार्थम्।
प्रतिदिनम् एकं व्याख्यानमिति रीत्या प्रत्येकं महापुराणम् अधिकृत्य विशिष्टं व्याख्यानं भविष्यति। ते व्याख्यातारः मनीषिणः तत्तत् पुराणगतं विशेषं, यतः एकैकं पुराणमपि महदस्ति। स्कन्दपुराणादि तावत् 81 संहिता इति 81,000 श्लोकास् इति वदन्ति। तर्हि तादृशं पुराणम् एकेन व्याख्यानेन वयं चुलुकीकृत्य दर्शयितुं न पारयामः। अतः सर्वानपि वयं मनीषिणः प्रार्थितवन्तः यत् संक्षेपेण तस्य पुराणस्य माहात्म्यं यदि प्रतिपाद्येत तर्हि समाजस्य महान् उपकारो भवेदिति। अतः ह्यः अस्माभिः श्रुतं बनारस् हिंदू यूनिवर्सिटीतः वरिष्ठ प्राध्यापकाः महान्तः सांख्ययोगादिशास्त्रप्रवीणाः प्रोफेसर के शर्मा महोदयाः समग्रं पुराणवाङ्मयम् अधिकृत्य तस्य स्वरूप स्वभावादितः आरभ्य तस्य भेदपर्यन्तं विशेषांशान् अस्माकं पुरतः स्थापितवन्तः। तथा इतः परमपि प्रत्येकं व्याख्यानं तादृशं भविष्यति यत् आजीवनम् अधीत्य यान् विषयान् वयं ज्ञातुं न शक्नुमः तावन्तः विषयाः एकेन व्याख्यानेन, एकस्मिन् विज्ञाते सर्वमिदं विज्ञातं भवतीव, एकस्मिन् व्याख्याने संश्रुते सर्वं पुराणवाङ्मयं संश्रुतं भवतीव व्याख्यानानि तथा भवन्ति। अतः भवतः सर्वान् पुनश्च प्रार्थये यत् एतादृश व्याख्यानानां प्रयोजनं स्वयम् अनुभवन्तु, इतरांश्च अनुभावयन्तु इति उक्त्वा अद्यतन व्याख्यानार्थं समुपस्थिताः परमादरणीयाः आचार्य नरेन्द्र काप्रे महोदयाः, यथा भवन्तः बहुधा जानन्ति अत्र भवन्तः वेदशास्त्रादि संपन्नाः निष्ठावन्तः आचारभूताः स्वनाम धन्याः, न केवलं भारतदेशे इतरत्र च भारतदेशस्य प्रतिष्ठां संवर्धयन्तः सर्वदा तत्र तत्र पर्यटन्ति। तादृशाः आचार्याः अद्य पद्मपुराणम् अधिकृत्य अस्मान् बोधयितुं, तस्मिन् विषये अस्माकं ज्ञानं परिवर्धयितुं समागताः। तेभ्यः अहम् आदौ नमोवाकं समर्पयामि। ततः भवतां सर्वेषां स्वागतं कृत्वा जोशी महोदयस्य कृते इदानीम् इयं प्रार्थना यत् अग्रे सभा प्रवर्तताम्। धन्यवादः सर। महोदयः नरेन्द्र काप्रे महोदय व्याख्यानस्य आरम्भं कुर्वन्तु। नमः सर्वेभ्यः। अहो भाग्यं यत् संस्कृतपरिषदा यानि उत्तमोत्तमानि कार्याणि कृतानि इदानीं चलन्ति, अग्रे भविष्यन्ति। तत्र तत्र ये आचार्याः प्रधानाः तेषां निष्ठा, तेषां वैदिकवाङ्मयस्य रक्षणार्थं प्रचारार्थं यः श्रमः सः सर्वोपि अत्यन्तं समुन्नतः एव। तदर्थं सर्वोपि देशः तेषां ऋणी एव भवति। अद्य अत्र सभायां नैके ज्येष्ठाः उपस्थिताः, यथा ब्रह्मश्री नीलकण्ठमहोदयाः, अन्ये विद्वांसः। मुख्यतः
इदानीं संस्कृतपरिषदः प्रमुखाः मधुसूदनमहोदयाः अन्ये सर्वे आचार्याः सर्वानपि अहं प्रणमामि। मम कृते अयम् उत्तमः अवसरः परमात्मनः मयि कश्चन प्रसादः श्रीगुरुचरणानां कृपालेशः यत् अत्र अस्यां व्याख्यानमालायां प्रथमं पुष्पं प्रथमं कुसुमं ग्रथितुम् अहम् आहूतः। अत्र इयं व्याख्यानमाला वैकुण्ठवासिनां वेदशास्त्रपण्डितानां रामानुजाचार्याणां स्मृतौ अस्ति इति कश्चन महाविशेषः। तेषां विषये अध्यक्षाः पूर्वम् उक्तवन्तः। अहमपि बहुवारं तेषां दर्शनं तेषां भागवतश्रवणं ततश्च शास्त्रीयाणाम् अंशानां तेभ्यः विवरणादिकम् अत्यन्तं कृपया ते बोधितवन्तः, येन अहं तत्र लब्धवान्। तादृशानां महापुरुषाणां वैष्णवोत्तमानां स्मृतौ एषः उत्तमः कश्चन व्याख्यानमालाक्रमः आयोजितः इति आदौ तानपि प्रणम्य अहमिदानीम् आरम्भं कर्तुम् इच्छामि। यतोहि पुराणस्य विचारः इति कारणेन काचन पौराणिकी पद्धतिः आदौ मङ्गलाचरणं भूयात्, किञ्चित् भगवन्नाम संकीर्तनमपि भूयात्। अतः आदौ मङ्गलाचरणेन आरम्भं करोमि। गणेशाय नमस्तुभ्यं हेरम्बायैकदन्तिने स्वानन्दवासिने नित्यं ब्रह्मणस्पतये नमः। नमस्ते शारदे देवी काश्मीरपुरवासिनी त्वामहं प्रार्थये नित्यं विद्यादानं च देहि मे। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। नमामि गोविन्दपदारविन्दं सदेन्दिरानन्दनमुत्तमाढ्यं जगज्जनानां हृदि सन्निविष्टं महाजनैकायनमुत्तमोत्तमम्। स्वच्छं चन्द्रावदातं करिकरमकरक्षोभसञ्जातफेनं ब्रह्मोद्भूतिप्रसक्तैः व्रतनियमपरैः सेवितं विप्रमुख्यैः ओङ्कारालङ्कृतेन त्रिभुवनगुरुणा ब्रह्मणा दृष्टिपूतं संभोगा भोगरम्यं जलम् अशुभहरं पौष्करं नः पुनातु। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। श्रूयतां देवदेवेश नारायण जगत्पते त्वदीयेनावधानेन कथयिष्ये शुभाः कथाः। कृपया सर्वे नाम संकीर्तनं कुर्मः निमेषद्वयम्।
हरिनारायण दुरित निवारण, हरिनारायण दुरित निवारण, परमानंद सदाशिव शंकर, परमानंद सदाशिव शंकर, भक्त जन प्रिय पंकज लोचन, भक्त जन प्रिय पंकज लोचन, नारायण तव दासोहम, नारायण तव दासोहम, भक्तवत्सल भगवतः विजयोस्तु, संस्कृत मातुः विजयोस्तु, संस्कृत परिषदः विजयोस्तु, संस्कृत परिषद अध्यक्ष प्रभृति सर्वेषां विजयोस्तु, श्रोतॄणां विजयोस्तु। अनंत कल्याण गुणगण निधानः सच्चिदानन्दः श्रीमान् नारायणः तत्परिकर जनाः भक्ताः श्रोतारः विद्वांसः पंडिताः वयं पद्मपुराणस्य स्वरूप परिचयार्थम् इदानीं उपविष्टाः। पुराणम् इति विद्यासु एका प्रमुखा श्रेष्ठा मुख्यतमा विद्या। काः विद्याः अध्येतव्याः इति तत्र पुराणन्यायमीमांसा धर्मशास्त्राङ्गमिश्रिताः वेदाः स्थानानि विद्यानां धर्मस्य च 14 इति निर्देशः। तत्र अत्यन्तं प्रधानभूता विद्या पुराणविद्या। यत्र तत्वनिर्णयार्थं धर्म आचरण विषयक सम्यक् अवगमनार्थं विचारार्थं परिषत् भवति, तस्यां परिषदि पुराणवित् एकः अवश्यं भवेत् इति शास्त्रकाराणाम् आशयः निर्देशः। यस्यां संसदि पुराणज्ञः न भवति तस्यां संसदि उत्तमः धर्मः निर्णीतो न भवति, तत्त्वञ्च स्पष्टतया प्राप्तं न भवति, लब्धं न भवति, अवगतं न भवति। पुराणानां श्रेष्ठत्वम् इतिहासपुराणाभ्यां वेदं समुपबृंहयेत् इति प्रसिद्धेन वाक्येन स्पष्टमेव अस्ति। पुराणानां स्वाध्याये अंतर्भावः अपि वैदिकवाङ्मये स्पष्टतया निर्दिष्टः अस्ति। यथा अथ स्वाध्यायमधीत ऋचो यजुंषि सामान्यथर्वाङ्गिरसो ब्राह्मणानि कल्पान् गाथानाराशंसीरितिहासपुराणानि इति तत्र निर्दिष्टमस्ति। स्वाध्यायोऽध्येतव्यः, स्वाध्यायान् मा प्रमदितव्यम्। अस्य
वेद आदेशस्य सार्थकता तदा एव सिद्ध्यति यदा पुराणानाम् अभ्यासः स्वाध्यायः नित्यं भवति। एवं बहूनि प्रमाणवाक्यानि संप्रदायाः परम्पराः अनुष्ठानम् उपदेशाः तथा लभ्यन्ते श्रूयन्ते यत् नित्यं पुराणश्रवणं कर्तव्यम्। वेदसंस्कृति समिति पक्षतः गतवर्षे अस्माभिः सदाचारस्वरूपम् इति शीर्षकं स्वीकृत्य प्रातःकाल प्रभृति रात्रिपर्यन्तं कथं कालयापनं कस्मिन् काले किं कर्तव्यम् एते विषयाः चिन्तिताः। तत्रापि स्पष्टतया निर्देशः अस्ति दिवसस्य षष्ठो भागः सप्तमो भागश्च पुराणश्रवणादिना नेयः। पुराणश्रवणं मुख्यो धर्मः मुख्यं जीवनकर्म इति निर्दिष्टमस्ति। तत्र हेतुः एषः एव। पुराणश्रवणेन जीवने नूतनत्वं सर्वदा सिद्ध्यति, पुनः पुनः सूक्ष्मांशानां प्रकाशनं भवति, अंतःकरणस्य शान्त्यर्थं तृप्त्यर्थं परितोषार्थं पुराण श्रवण कालेन सर्वोपि दिवसः अहोरात्रात्मकः कालः उत्साहेन भवति। एवं बहूनां जीवनानि सन्ति आसन् आवश्यकञ्च। अतः पुराणश्रवणम् अत्यन्तं प्रधानं। पुराणमिति एका श्रेष्ठा विद्या, धर्मस्य निर्णयार्थं तत्त्वस्य अवगमनार्थं। पुराणेषु 18 महापुराणानि, उपपुराणानि, क्षेत्रपुराणानि एवं बहु विविधता वर्तते। तत्र महापुराणानि इति 18 संख्याकानि सन्ति। तेषु कानिचन वैष्णवपुराणानि, कानिचन शैवपुराणानि इति सामान्यतया लोके वदन्ति। उपरिष्टात् नाम पठनेन वा अथवा नाम श्रवणेन, किंच यदि महर्षेः वेदव्यासस्य अंतरंगं किम्, आंतरिको भावः कः इति यदि वयं पश्यामः तर्हि एवमेव सिद्ध्यति यत् पुराणेषु शैवं पुराणं भिन्नं वैष्णवं पुराणं भिन्नम् एवं भावः नास्ति। सर्वं पुराणं वैष्णवं, सर्वं पुराणं शैवं। यतोहि शिवस्य विष्णोः मध्ये अन्तरम् इति महर्षिः ईषदपि न काङ्क्षति, न बोधयति, न इच्छति च, अपि तु
सर्वथा सर्वदा सर्वत्र अभेदम एव ख्यापयितुं दर्शयितुं तेषां सर्वोपि प्रयत्नः। तच्च समग्रस्य वैदिकवाङ्मयस्य आलोडनेन सुस्पष्टमेव अस्ति। तथापि आग्रहपूर्वकं केचन भेदं भावयन्ति बोधयन्ति, तत् अत्यन्तं दुःखकरमेव। अस्तु, एतावता पुराणवाङ्मयं सर्वमपि वेदार्थप्रकाशार्थमेव। पुराणानाम् अपि नित्यत्वं यथा वेदविषये अपौरुषेयाः वेदाः नित्याः वेदाः इति, तथा पुराणानां विषये अपि एकं वचनं प्रसिद्धमस्ति, युगान्ते अंतर्हितान् वेदान् सेतिहासान् महर्षयः लेभिरे तपसा पूर्वम् अनुज्ञाता स्वयं हुआ। अनेन वाक्येन बहुत्र पुराणशब्देन इतिहासः गृहीतो भवति, बहुत्र इतिहासशब्देन पुराणानि अपि संगृहीतानि भवन्ति। पदद्वयम् एव सर्वत्र अपेक्षितम् इति नास्ति। केवलं पुराणम् इति पदेन तत्र इतिहासः अन्तर्भूतः भवत्येव। केवलम् इतिहासपदकथनेनापि तत्र पुराणानि अन्तर्हितानि भवन्त्येव। एषः कश्चन साम्प्रदायिकसिद्धान्तः। अस्तु, तेन पुराणविद्या अपि नित्यविद्या। महर्षिः व्यासः श्रीमन्नारायणः पुनः पुनः प्रतियुगचतुष्के प्रतिकल्पे प्रतिमन्वन्तरे पुनः पुनः तेषां शिष्यशिक्षारूपेण बोधनं करोति, पुनः ग्रथनं करोति। एवं प्रकारेण वयं पश्यामः। पुराणानाम् अनेकानि लक्षणानि तत्र तत्र प्रतिपादितानि भवन्ति। तत्र वयम् इदानीं विशिष्य यतो हि पद्मपुराणं पश्यन्तः स्मः, अतः पद्मपुराणं पञ्चलक्षणात्मकम् इति निर्दिष्टमस्ति। इदं पञ्चलक्षणात्मकं यत् पद्मपुराणम् इदम् अत्यन्तं विशिष्टं पुराणं, यत्र च पञ्चखण्डाः सन्ति। प्रथमः सृष्टिखण्डः, द्वितीयः भूमिखण्डः, तृतीयः स्वर्गखण्डः, चतुर्थः पातालखण्डः, पञ्चमः उत्तरखण्डः अथवा क्रियाखण्डः। एवं खण्डाः अत्र सन्ति। आहत्य पद्मपुराणे 28,600 अध्यायाः सन्ति। पद्मपुराणे एतेषु खण्डेषु एतेषु अध्यायेषु आहत्य 55,000 श्लोकाः इति प्रसिद्धिः। एवं यत्
पद्मपुराणम् अत्र लक्षणानुसारेण सर्गस्य वर्णनं तु अवश्यं भवत्येव। मन्वन्तराणां विषयाः भवन्त्येव, ततश्च वंशाः वर्णिताः भवन्ति एव। बह्व्यः अवतारसम्बन्धिन्यः कथाः सन्त्येव। विशिष्टाः केचन उत्तमाः अंशाः तत्त्वबोधाश्च अस्मिन् पुराणे दृश्यन्ते। पुराणानां माध्यमेन महर्षयः वेदव्यासाः सर्वोऽपि समाजः आबालस्त्रीवृद्धाः ये वैदिकानि कर्माणि वेदोक्त वेदप्रतिपादितं तत्त्वं समयाभावेन वा अनुकूलता अभावेन वा ज्ञातुम् असमर्थाः भवन्ति, कर्तुम् असमर्थाः भवन्ति। तेषां सर्वेषाम् अनुग्रहार्थमेव कृपया मुनिना कृतम् इति एकं वाक्यं प्रसिद्धमस्ति। अत्यन्तं कृपया सः मुनिः व्यासः पुराणानि बोधयति। अतः अत्यन्तं सुलभतया पुराणेषु प्रायः सर्वत्र विस्तारः एव भवति, किञ्च केषुचन अंशेषु संक्षेपः अपि भवति। सर्वेषां दर्शनानां, सर्वेषां शास्त्राणां तत्त्वप्रकाशनम् अपि पुराणेषु प्रधानतया भवति। इतिहासरूपेण वंशानां क्रमाः अनेन मानव इतिहासस्य स्पष्टबोधार्थमपि पुराणानि अत्यन्तम् उपादेयानि भवन्ति। भारतस्य अखण्डत्वम्, एकरसत्वं, समरसत्वमपि पुराणानां दर्शनेन श्रवणेन स्पष्टं भवति। इदानीं ये आक्षेपाः भारतविषये तत्र तत्र श्रूयन्ते, पुराणानाम् अध्ययनानन्तरं सः भावः सर्वथा नश्यत्येव। अनेन सह पुराणेषु सर्वसाहित्यरसाः अपि वयम् अनुभवामः। तत्र शृङ्गारः अपि दृश्यते, तत्र कारुण्यमपि भवति, तत्र वीररसः अपि भवति, रौद्ररसः अपि भवति, भयानकरसः अपि भवति। पुराणेषु अविद्यमानः अंशः इति प्रायः नास्ति। अन्यासु विद्यासु यद्यत् भवति तत्त्वं वा बोधाः वा धर्मविषये वा समाजविषये वा वर्णाश्रमाणां विषये वा तत्सर्वमपि पुराणेषु भवति।
तत्सर्वं पद्मपुराणे अपि अत्यन्तं विस्तरेण सुस्पष्टतया महर्षयः बोधितवन्तः। इदानीं वयं क्रमशः एकैकस्मिन् खण्डे के विषयाः मुख्यतया प्रतिपादिताः इति यदि पश्यामः तर्हि प्रथमः यः सृष्टिखण्डः यस्य प्रथमश्लोकः मङ्गलाचरणरूपेण आदौ वयं पठितवन्तः। नमामि गोविन्दपदारविन्दं सदेन्दिरानन्दनमुत्तमाढ्यं जगज्जनानां हृदि सन्निविष्टं महाजनैकायनम् उत्तमोत्तमम्। एवं प्रकारेण लक्ष्मीकान्तस्य जगज्जनानां हृदि सन्निविष्टस्य महाजनानाम् एकमेव यत् उत्तमोत्तमम् अयनं तादृशस्य श्रीमहालक्ष्म्याः भगवत्याः उत्तम श्रेष्ठ आनन्दकरस्य पदारविन्दमेव अस्माकं सर्वेषां शरण्यं। तान् भगवतः पदारविन्दान् वयं साक्षात् कदा द्रक्ष्यामः, तदर्थमेव समग्रं मानवं जीवनं, तदर्थमेव सर्वेपि धर्माः, सर्वा अपि विद्याः, सर्वाः अपि क्रियाः। यद्यपि चत्वारः पुरुषार्थाः इति धर्म अर्थ काम मोक्ष एवं क्रमेण परिगणनं पुरुषार्थानां विषये विस्तृतं चिन्तनम् अभ्यासः विचारः भवति। एतत् सर्वम् एकत्र, किंच पुराणानां यः बोधः सः एकत्र। यथा भगवद्गीतायां तमेव शरणं गच्छ सर्वभावेन, तथा सर्वेषां पुराणानामपि परमं तात्पर्यं तत्रैव अस्ति। यत् अन्ततो गत्वा अस्माकं लक्ष्यं भगवच्चरणारविन्द दर्शनं, साक्षात्कारः। यद्यपि वेदांत शास्त्रे मोक्षः अन्तिमः इत्यादिकं प्रतिपादितं भवति, तत्सर्वं यथास्थितम् अस्ति। पुराणेषु अपि ते विषयाः बोधिताः भवन्ति, किंच भगवच्चरणारविन्दयोः अचञ्चल भक्तिः, अनुत्तमं प्रेम, तत्रैव सर्वसमर्पणं जीवनस्य सार्थकता। एवं प्रकारेण जीवनं पुराणेषु प्रदर्शितं भवति, पुराणेभ्यः ज्ञातं भवति। तत्र यतो हि पूर्वयुगेषु युगधर्मरूपेण यद्यपि
पुराणेषु कलियुगे दानधर्मः इति, द्वापरयुगे पूजाधर्मः इति, तत्पूर्वं यज्ञधर्मः इति, तत्पूर्वं तपोधर्मः इति दृश्यते। तथापि पुराणानां प्रवचनं यज्ञेषु एव मुख्यतया वयं पश्यामः। यत्किं वा पुराणं पश्यामः तत्र पुराणप्रसङ्गः कुत्र भवति तर्हि ऋषयः ये भगवन्तम् आराधितुं ज्ञातुं प्राप्तुम् एकीभूय नाम एकत्र आगत्य उत्तमे क्षेत्रे यज्ञानुष्ठानं कुर्वन्ति। तत्र यज्ञानुष्ठाने पौर्वाह्निकी क्रिया, माध्याह्निकी क्रिया, सायंकालीन क्रिया एवं आचरणं दृश्यते। यतो हि तथा विधानं। तर्हि पौर्वाह्निकी क्रिया विषये तत्र प्रातः सवनमिति, माध्यन्दिनं सवनमिति, तृतीयं सवनमिति वेदेषु शब्दाः सन्ति। तर्हि द्वयोः सवनयोः मध्ये यः समयः दृश्यते, नाम प्रातः सवनं समाप्तं, माध्यन्दिनसवनार्थम् इतोपि समयः अस्ति, मध्ये समयः अस्मत्कृते यः उपलब्धः तस्य समयस्य सदुपयोगः पुराणनिमित्तेन एवं प्रकारेण न एव सर्वेषामपि पुराणानां प्रसङ्गाः दृश्यन्ते। तत् अत्रापि अस्ति। एकदा मुनयः सर्वे ज्वलज्वलनसन्निभाः हिमवद्वासिनः सर्वे मुनयः वेदपारगाः। इतः आरभ्य बहुभ्यः देशेभ्यः बहुविधाः सशिष्याः मुनयः निर्मलचित्ताः नैमिषक्षेत्रं समायाताः। तत्र च यज्ञसमये मध्ये शौनकं द्रष्टुम् इच्छन्ति। शौनकः इति कश्चन विशिष्टः उत्तमः ज्येष्ठः आचार्यः, यः उत्तमः वक्ता, वेदशास्त्र पुराण ज्ञाता, पारंगतः, तस्य मुखारविन्दात् ते श्रोतुमिच्छन्ति। सः ज्येष्ठः वृद्धः, तस्मै उत्तमम् आसनं प्रकल्प्य मधुपर्कादिना सम्यक् सम्पूज्य तत्र प्रश्नाः भवन्ति। तत्र सर्वे ऋषयः रोमहर्षणः अपि व्यासशिष्यः उपस्थितः अस्ति। तत्र पुराणचर्चा प्रारब्धा। तदानीं ते ऋषयः वदन्ति, पौराणिकमहाबुद्धे रोमहर्षणसुव्रत त्वत्तश्रुता महापुण्याः पुरा पौराणिकीः कथाः साम्प्रतञ्च प्रवृत्ता स्म कथायां सक्षणा हरेः। एवमुक्त्वा स वै पुंसां परो धर्मः यतो भक्तिरधोक्षजे इति भवन्मुखारविन्दात् वयं श्रुतवन्तः।
तत्तु वयं पूर्वं श्रुतवन्तः। इदानीम् अन्यान् अंशान् वयं श्रोतुकामाः इति तीर्थानां पुण्यदातॄणां नामानि किल कीर्तय, कानि पुण्यानि केशिलोच्चयाः पूज्याः, नद्यश्च काः पराः, तथा च पापहराः पुण्याः नृणां कथाः काः, एतत् सर्वं महाभाग कथयस्व यथाक्रमम् इति प्रार्थयन्ति। तेषां प्रार्थनानन्तरं सः रौमहर्षिणिः व्यासशिष्यः पुराणप्रवक्ता आरभते। साधु साधु महाभागाः साधु पृष्ठं तपोधनाः तं प्रणम्य प्रवक्ष्यामि पुराणं पद्मसंज्ञकम् पाराशर्यं परमपुरुषं विश्ववेदैकयोनिं विद्याधारं विपुलमतिदं वेदवेदान्तवेद्यं शश्वच्छान्तं स्वमतिविषयं शुद्धितेजो विशालं वेदव्यासं विततयशसं सर्वदाहं नमामि। एवं स्वगुरुचरणान् सह प्रणमति। तदनन्तरं नमो भगवते तस्मै व्यासाय अमिततेजसे यस्य प्रसादाद् वक्ष्यामि नारायणकथामिमाम्। एवम् उपक्रम्य प्रवक्ष्यामि महापुण्यं पुराणं पद्मसंज्ञितम्। भवताम् अभिप्रायानुसारेण अहं पुराणं पद्मसंज्ञकं पुराणं महापुण्यं प्रवक्ष्यामि। अत्रैव वदति सहस्रं पञ्चपञ्चाशत् षड्भिः खण्डैः समन्वितं तत्र आदौ आदिखण्डं स्यात् भूमिखण्डं ततः परं ब्रह्मखण्डं च तत्पश्चात् ततः पातालखण्डकं क्रियाखण्डं ततः ख्यातम् उत्तरं खण्डमन्तिमम् एतदेव महापद्मम् उद्भूतं यन्मयं जगत् तद्वृत्तान्ताश्रयं तस्मात् पद्ममित्युच्यते बुधैः। एवं प्रकारेण एतैः खण्डैः इदम् उत्तमं ज्ञानपद्मं भक्तिपद्मं यन्मयं सर्वं जगत् अस्ति तत् उद्भूतम्। अत्र ये वृत्तान्ताः सन्ति तेनैव इदं पुराणं पद्म इति नाम्ना प्रसिद्धम्। एतत् पुराणम् अमलमस्ति। अत्र निर्मलं विष्णुमाहात्म्यं वर्णितमस्ति। एतत् पुराणं नूतनमिति न, देवदेवः हरिः पुरा ब्रह्मणे प्रोक्तवान्, ब्रह्मा नारदाय प्रोक्तवान्, नारदः अस्मद्गुरून् प्रति प्रोक्तवान्, स च अस्माकं गुरुः व्यासः अस्मान् इतिहाससहितानि सर्वपुराणानि बोधितवान्। तदेव अहम् अतिदुर्लभं यस्य श्रवणेन सर्वपापेभ्यः नरः मुच्यते सर्वतीर्थाभिषेकफलं लभते तत् पद्मपुराणम् अहं वक्ष्यामि। परया भक्त्या श्रद्धया च यत् केवलं श्रवणमात्रेण मुक्तिं प्रयच्छति तादृशं पुराणम् अहं वक्ष्यामि। यदि कश्चन श्रद्धाहीनः अपि इदं पुराणं शृणोति तस्यापि पुण्यसञ्चयः भवति। अतः अवश्यं पद्मपुराणस्य श्रवणं कुर्वन्तु। तत्र यत् आदिखण्डमस्ति यत् पुण्यकारकं पापनाशकं सशिष्याः भवन्तः सर्वे अत्र उपस्थिताः शृण्वन्तु इति तान् अभिमुखीकृत्य सूतः आरम्भं करोति। अत्र पुराणप्रवाचकः महाभागः सूतः रौमहर्षिणिः नाम यस्य
स्वशरीरे हर्षेण रोमाञ्चः भवति, यस्य मुखारविन्दात् भगवत्तत्त्वं पुराणकथाः श्रुत्वा श्रोतॄणामपि हर्षेण रोमाञ्चः भवति, तादृशः पुराणज्ञः भवति, पुराणवक्ता भवति, सः तत्र सर्वं पुराणं वक्ष्यति। यतोहि एकघण्टाभ्यन्तरे एव विचारः कर्तव्यः इति कारणेन अत्यन्तं संक्षेपेण एव वक्तव्यमस्ति। एतावता एव महान् कालः समायातः। तत्र आदौ विश्वस्य उत्पत्तिः कथं जाता, विश्वस्य विस्तारः कीदृशः अस्ति, तत्र सात्विकी सृष्टिः, राजसी सृष्टिः, तामसी सृष्टिः, एवं देवतानां सृष्टिः, मनुष्याणां सृष्टिः, तथैव लोकानां सृष्टिः, एतत् सर्वम् आदौ प्रतिपादयन्ति। तदनन्तरं पर्वतानां, नदीनां, क्षेत्राणां नामानि, तेषां स्थितिः कुत्र कस्मिन् देशे अस्ति तदपि सर्वं वर्णयन्ति। केवलं पुराणेषु यथा भौगोलिकं वर्णनमस्ति तत् पश्यामश्चेदपि भारतस्य अखण्डत्वं स्वतः एव सिद्ध्यति। अत्र विशिष्य नर्मदायाः, काशीक्षेत्रस्य, प्रयागक्षेत्रस्य च विस्तृतं वर्णनं वयं पश्यामः। तथैव आश्रमधर्मान् अपि वयम् अत्र पश्यामः, दानधर्मान् वयम् अत्र पश्यामः, गृहस्थधर्मान् अत्र पश्यामः, वानप्रस्थधर्मान् अपि अत्र वयं पश्यामः, सन्न्यासधर्मान् अपि पश्यामः। पुनः अस्य प्रथमखण्डस्य अन्ते भगवतः श्रीमन्नारायणस्य मुख्यः अवतारः इति पुराणेषु यः प्रसिद्धः कृष्णस्तु भगवान् स्वयम् इति यः भगवान् श्रीकृष्णः, तस्य जन्म संबंधी यद् व्रतं, जन्माष्टमी व्रतमिति, तस्य विधानम् अत्र पद्मपुराणे वर्णितमस्ति। अत्र च भगवत्याः राधायाः अपि जन्मवृत्तान्तवर्णनं, जन्माष्टमी वर्णनम् अपि अत्र अस्ति। न केवलं वर्णनम् अपि तु तत्र कथम् आराधनं कर्तव्यम्, आराधनस्य विधिः कः इत्यादि अंशाः अपि तत्र वर्णिताः सन्ति। अनन्तरं यदि वयं द्वितीयं खण्डं पश्यामः तर्हि तत्र अवतारवर्णना अंतर्गतं श्रीरामचरित्रं सम्पूर्णं दृश्यते। तथैव भगवतः श्रीकृष्णस्यापि बहु विस्तृतं चरित्रम् अत्र दृश्यते। तेन च सह ध्यान नाम योगशास्त्र अनुरोधेन सगुणध्यानं, निर्गुणध्यानम् एवञ्च योगशास्त्रमपि प्रतिपादितमस्ति।
कालानुरोधेन बहूनि उत्तमोत्तमानि व्रतानि पुराणे प्रतिपादितानि भवन्ति। पुराणे उत्तमाः धर्माः अपि प्रतिपादिताः भवन्ति। तेषु अनेके धर्माः अनेकानि व्रतानि यानि आभारतं सर्वत्र लोके नित्यं अनुष्ठाने सन्ति, प्रचारे सन्ति। तेषाम् आदिकथनं पद्मपुराणेन एव सम्पन्नमिति अस्य विशेषः। तत्र आदौ वैशाखमाहात्म्यकथनं। वैशाखमासः यद्यपि कालगणनारूपेण वयं वसन्तः इति वदामः, किञ्च लक्षणं प्रायः इदानीं वैशाखे ग्रीष्मलक्षणानि एव वयम् अनुभवामः। तस्य वैशाखमासस्य के विशेषाः, सः कालः कीदृशः, वेदे तु स्पष्टतया आधानार्थं वैशाखमासस्य निर्देशः दृश्यते एव। कृत्तिका स्वग्निनादधीत अग्निनादधीत यस्यां पूर्णिमायां अग्न्याधानं वसन्ते ब्राह्मणः अग्निनादधीत ग्रीष्मे राजन्यः शरदि वैश्यः एवं वसंत ऋतौ आधानं भवेत्। तच्च आधानं पूर्णिमायां भवेत्। एवं वेदे वैशाखस्य वैशिष्ट्यम् अस्ति एव। तत्र वैशाखमासस्य अत्यन्तं विस्तृतं वर्णनं, माहात्म्यं प्रत्येकस्य दिनस्य, नाम वैशाखमासे 30 दिवसाः भवन्ति। 30 दिवसानामपि विशेषाः, तेषु दिवसेषु कर्तव्यं व्रतं, भगवतः आराधनाक्रमः, तत्र प्रार्थना कीदृशी, तत्र मन्त्राः के, तत्र निवेदनं किं कर्तव्यं, कालः कीदृशः, स्नानस्य विधिः कः, वैशाखे दानस्य विशेषाः केषां वस्तूनां दानं कर्तव्यं, तस्य फलानि कीदृशानि भवन्ति। यतो हि फलाभिमुखता जनानां सामान्यः स्वभावः। अतः फलश्रुतिकथनं पुराणेषु एकः विशिष्टः अंशः दृश्यते। फलानि श्रुत्वा क्वचित् जनानां प्रवृत्तिः भवति। ये विरताः अथवा विमुखाः भवन्ति, ते अपि फलश्रुतिं ज्ञात्वा प्रवृत्ताः भवन्ति। एवं पुराणश्रवणानन्तरम् अस्माकं जीवनं परिवर्तितम्, अस्माकं महान् लाभो जातः। एवं नैके सज्जनाः तत्र तत्र तेषु तेषु कालेषु अस्मान् बोधितवन्तः। अतः तादृशं माहात्म्यं फलश्रुतिसहितम् अत्र अस्ति। अस्मिन्नेव सन्दर्भे कश्चन महीरथः इति राजा पूर्वमासीत्, यस्य विस्तृता कथा वर्णिता अस्ति। तत्रैव नरकानां स्वर्गाणां च विस्तृतं वर्णनम् अपि वयं पश्यामः। तदनन्तरं तृतीयमस्ति ब्रह्मखण्डं, यस्मिन् ब्रह्मखण्डे आरम्भस्तु कलो येषां जन्म
तेषाम् उद्धरणाय उपायान् वदन्तु इति प्रश्नस्य समाधानरूपेण सूतशौनकसंवादात् एव एषः खण्डः आरभते। अत्र महर्षेः व्यासस्य महर्षेः जैमिनेः संवादः, तत्र हरिभक्तिवर्णनं, विष्णुभक्तानां महिमावर्णनं, वैष्णवानां लक्षणानि कीदृशानि सन्ति इति अत्रैव महर्षिः व्यासः नाम गुरुः शिष्यं प्रति जैमिनिं प्रति भगवद्मन्दिरे लेपनमार्जनादिकं कथं कर्तव्यम् इतः आरभ्य बहून् भगवद् आराधन संबन्धान् विषयान् विस्तृततया वर्णयन्ति। तन्निमित्तेन कथाः अपि बोधयन्ति। अनन्तरं यथा पूर्वस्मिन् खण्डे वैशाखमासस्य माहात्म्यं वर्णितं, तथा अस्मिन् खण्डे कार्तिकमासस्य माहात्म्यं, विशिष्य तेलुगुभाषी प्रान्तेषु कार्तिकमासविषये महती श्रद्धा दृश्यते। तर्हि कार्तिकमासस्य नियमाः के, आचरणं कथम्, एतत् सर्वं बहु विस्तारेण अत्र वर्णितमस्ति। तदनन्तरं जयन्ती व्रतम् इत्यस्य व्रतस्यापि अत्र वर्णनमस्ति। अस्य व्रतस्य आचरणेन वन्ध्यात्वदोषनिवारणपूर्वकम् उत्तमसन्ततिप्राप्तिः, वंशाभिवृद्धिः सिद्ध्यति इति तदर्थं कथाद्वारा उदाहरणदर्शनं, तथैव व्रताचरणस्य सर्वेपि विषयाः वर्णिताः। पुनः समुद्रमथनस्य यः ऐतिहासिकः प्रसङ्गः, यस्य वर्णनम् अन्यत्र अस्ति, तद् अत्र भवत्येव। वाराणां वर्णनस्य नाम सोमवारव्रतानि, मङ्गलवारव्रतानि, बुधवारव्रतानि, गुरुवारव्रतानि, एवं वारव्रतानामपि अत्र प्रवचनमस्ति। तदनन्तरम् एकादशी माहात्म्यवर्णनम्। एकादशी व्रतम् अत्यन्तं श्रेष्ठं, तद्विषये प्रधानतया बोधयति पद्मपुराणम्। तत्र शुक्लपक्षस्य द्वादशाः एकादश्यः, कृष्णपक्षस्य तथैव द्वादशसङ्ख्याकाः एकादश्यः। अनेन सह पुनः अधिकमासस्य एकादशी द्वयम्, एवं षड्विंशतिसङ्ख्याकानाम् एकादशीनां, तेन सह अन्येपि केचन विशेषाः प्रति एकादश्याः नामनिर्देशपूर्वकं तस्मिन् दिने कथम् अनुष्ठानं कर्तव्यं, को मन्त्रः, को विधिः, एकादशी सम्बद्धा कथा, नियमाश्च वर्णिताः सन्ति। तदनन्तरं भगवतः श्रीरामस्य यः अश्वमेधः आसीत्, यस्य रामायणे तु अत्यन्तं सूक्ष्ममेव वर्णनं, किञ्च अत्र पद्मपुराणे
बहु विस्तृतं राम अश्वमेधस्य वर्णनं भवति। तत्र नैकाः कथाः, नैके विशेषाः। तदनु बहूनां देशानां राज्ञां तीर्थानाम् अपि वर्णनं, केवलम् अत्र विषयाणां सङ्ग्रहमपि पठामः तर्हि तदर्थमपि घण्टात्मकः कालः न्यूनः एव भवति। विशिष्य वृन्दावनक्षेत्रस्य वर्णनमपि अस्मिन्नेव खण्डे अन्ते दृश्यते। पुनः वयं यदि अग्रे गच्छामः तृतीयखण्डस्य विषयं दृष्ट्वा, तर्हि सृष्टिखण्डे चतुर्थः खण्डः पातालखण्डः, तस्य संक्षेपेण वयं पूर्वमेव दृष्टवन्तः। अत्र पुनः मरुतां जन्मकथा विस्तरेण वर्णिता अस्ति। पृथोः आख्यानम् अपि विस्तरेण अस्ति, इलस्य आख्यानमपि अस्ति। सोमवंशस्य, क्रोष्टुवंशस्य, यदुवंशस्य, निमिवंशस्य, चन्द्रवंशस्य एवं वंशानामपि वर्णनं। पुष्करतीर्थस्य विस्तरेण कथनम् अस्ति। तत्रत्याः अनेके विशेषाः, तेषां भक्तिः कीदृशी, स्वधर्मानुष्ठायिनां पुष्करमृतानां कथं गतिः भवति, पुष्करे सलिलप्राणत्यागिनां कीदृशी गतिः, तत्र ये तीर्थे वासं कुर्वन्ति तेषां गतिः कीदृशी, पुष्करे आचारः कीदृशः भवेत्, पुष्करे चान्द्रायणादीनाम् अनुष्ठानेन कीदृशो लाभः, एवं तदनु ब्राह्मणानां लक्षणानि कानि, ब्राह्मणानां गुणाः के भवेयुः, ब्राह्मणानाम् आचारः कथं भवेत्, तदनु प्रजापतेः यज्ञस्य अपि वर्णनं विस्तृतमस्ति। तत्रैव सरस्वत्याः अपि विस्तृतं वर्णनं, कथाः अत्र सन्ति। धर्माणां निरूपणे सूर्यस्य अधिकतया आराधनादिकम् अत्र वर्णितं भवति। अन्यत्र यत् न्यूनं भवति तत् अत्र तु अधिकं भवति। सूर्यः प्रत्यक्षः देवः, तस्य आराधनं अवश्यं श्रद्धया सर्वैः कर्तव्यम्। एवं प्रकारेण बहूनि आख्यानानि अत्र वर्णितानि सन्ति। प्रायश्चित्तप्रकरणमपि विस्तरेण वर्णितमस्ति। सदाचारस्य वर्णनं पश्यामः। अनन्तरं रुद्राक्षमाहात्म्यं, धात्रीमाहात्म्यं, तुलसीमाहात्म्यं, गङ्गामाहात्म्यं,
गणेशस्य अग्रपूज्यत्वम् एवं विषयाः अत्र दृश्यन्ते। तथैव भूमिपुत्रः अंगारकः नाम मंगलग्रहः, तस्य उत्पत्तिकथा, तस्य पूजनादिकं कथं कर्तव्यम् इत्यादि विषयाः। तेन सह दुर्गा पूजा विधानं, चंडिका पूजा विधानं, चंडिका पूजा विधिः एवं कलियुगे दानानि कथं कर्तव्यानि, कलियुगे नवग्रहाणाम् आराधनं कथं कर्तव्यम् इत्यादि विषयाः अपि अत्र वर्णिताः सन्ति। अन्तिमं यदि वयम् उत्तरखण्डं पश्यामः, तत्र जालन्धरस्य कथा, कीर्तिमुखस्य, श्रीशैलमाहात्म्यं, हरिद्वारमाहात्म्यं, गयामाहात्म्यं, प्रयागमाहात्म्यं, अन्नप्रशंसा अन्नदानस्य माहात्म्यं, गोपीचन्दनस्य माहात्म्यं, दीपव्रतं, चातुर्मास्यव्रतानि, तथैव यत्र भगवतः वराहस्य प्राकट्यमासीत् तत् शूकरक्षेत्रमिति, तस्य शूकरक्षेत्रस्य माहात्म्यम् अत्र वयं पश्यामः। अधिकमासस्यापि नाम पुरुषोत्तममासः इति तस्य विशेषाः अपि वयम् अत्र पश्यामः। गोपूजनं, गोसंरक्षणं इत्यादि गोव्रतानि अपि अत्र वर्णितानि सन्ति। आभ्युदयिकस्तोत्रम्, अपामार्जनस्तोत्रम् एवं रोगनिवारणार्थं आत्मरक्षार्थं केचन विशेषाः अत्र वर्णिताः सन्ति। विष्णुसहस्रनामस्तोत्रं महाभारतात् वयं पश्यामः। अत्र पद्मपुराणे अपि विष्णुसहस्रनामस्तोत्रम् अन्यत् वर्णितमस्ति। तस्य माहात्म्यं विस्तरेण अत्र वर्णितमस्ति। विशिष्य भागवतं महापुराणमिति यद्वयं पश्यामः, पठामः, तस्य माहात्म्यं पद्मपुराणे वर्णितं वयं पश्यामः। 6 अध्यायात्मकं यद् भागवतमाहात्म्यं वयं शृणुमः, तत्र तत्र यत्र च गोकर्णस्य कथा मुख्यतया भवति, तन्माहात्म्यं भागवते वर्णितं नास्ति, अपि तु तन्माहात्म्यं पद्मपुराणे वर्णितमस्ति। तथैव ये अनेके उत्सवाः क्रियन्ते, यथा दोलोत्सवः, दमनकोत्सवः, पवित्रोत्सवः, तेषाम् उत्सवानाम् आचरणं कथं कर्तव्यम् इत्यादि विषयाः अपि अत्र वर्णिताः सन्ति। इतोपि विशेषः पद्मपुराणस्य भगवद्गीता अत्यन्तं श्रेष्ठतमः ग्रन्थः इति वयं सर्वे वदामः। भगवद्गीतायाः प्रत्येकस्य अध्यायस्य माहात्म्यं तदपि उदाहरणपूर्वकम्, उदाहरणार्थं काचन कथा, आख्यायिका, एवं प्रकारेण प्रत्येकस्य अध्यायस्य एवं 18 अध्यायानां माहात्म्यकथनार्थं 18 अध्यायाः अत्र स्वीकृताः सन्ति। तथैव कवीनां प्रियं यत् शाकुन्तल चरितं, यस्य आधारेण शाकुन्तलं नाटकमपि प्रसिद्धं जातं, तस्य शाकुन्तल नाटकवृत्तान्तस्य आधारः अपि
पद्मपुराणमेव तथैव रघुवंशः इति यः प्रसिद्धः काव्यग्रन्थः तस्यापि आधारभूतं पद्मपुराणमेव इति पद्मपुराणस्य अध्ययनेन वयं ज्ञातुं शक्नुमः। विशिष्य यमुनानद्याः माहात्म्यमपि अत्र पद्मपुराणे विस्तृतमस्ति। आख्यायिकाः तु बह्व्यः सन्ति। इतोपि विशेषः नाम यथा वैशाखमासस्य कार्तिकमासस्य विशेषाः प्रतिपादिताः तथैव माघमासस्यापि विशेषाः अस्मिन् पुराणे वर्णिताः सन्ति। माघमासे के धर्माः कानि कानि व्रतानि एवं तेन निमित्तेन महाशिवरात्रेः शिवस्य आराधनोत्सवः एते अंशाः अपि अत्र विस्तरेण वयं पश्यामः। तथैव पण्ढरपुरक्षेत्रविषये असंख्याताः भक्ताः अत्यन्तं श्रद्धया सेवनं कुर्वन्ति, पण्ढरपुरं गच्छन्ति, तत्र च श्रीविठ्ठलं पाण्डुरङ्गं भजन्ते। तस्य पुण्डलीकवरदस्य पाण्डुरङ्गस्य पण्ढरपुरक्षेत्रस्य च पण्ढरीपुरमिति तेलुगुभाषायां वदन्ति, किञ्च तत् साधु इति अहं न जाने। पण्ढरपुरम् इत्येव पुराणेषु पदं स्पष्टमस्ति। तस्य वर्णनमपि तस्य माहात्म्यमपि वयम् अत्रैव पद्मपुराणे पश्यामः। नृसिंहजयन्ती वयं आचरामः वैशाखमासे। तत्र नृसिंहव्रतस्य नृसिंहजयन्ती आचरणस्य च विधिम् अत्र वयं पश्यामः। वेदे यानि बहूनि आख्यानानि सन्ति तेषां विस्तारः अत्र दृश्यते। वेदे संक्षेपेण दृश्यन्ते, अत्र विस्तरेण पश्यामः। एवं संस्काराणां विषये अत्र बहु विस्तृतं प्रतिपादितमस्ति, बोधितमस्ति। अस्तु, अहं न जानामि समयः कियान् अस्ति इति। अहं मन्ये एतावता संक्षेपेण विषयान् प्रतिपाद्य सर्वस्यापि अन्तिमं तात्पर्यं येन केन प्रकारेण वा भवतु, कीदृशो वा स्वभावः भवतु, कस्मिन् वा देशे जन्म भवतु, कस्मिन् वा काले कस्मिन् वा वंशे जन्म भवतु, सः सर्वोऽपि जनः भगवन्तं प्राप्तुं स्वजीवनस्य अभ्युदयं साधयितुं योग्यः एव। यः यत्र अस्ति सः ततः आरभ्य सः यथा अस्ति तथा स्थितः सन् एव भगवन्तम् आराधितुं प्रभवति, अर्हति। एवं अत्यन्तम् उदात्ताः बोधाः, तदर्थं कथाः, वर्णनानि, फलश्रुतयः, माहात्म्यानि
अतः एव विस्तृतो ग्रन्थः। विस्तारस्य तात्पर्यं प्रत्येकः अपि प्रत्येकं जनः अवश्यम् अनेन मार्गेण गच्छेत्। सः अत्यन्तम् अज्ञः वा भवतु, यः कोऽपि वा भवतु, अश्रद्धाः वा भवतु, यतो हि अन्ततो गत्वा यथा आचार्याः वदन्ति, धनं मदीयं तव पादपङ्कजं कदा नु साक्षात् करवाणि चक्षुषा। यथा नारायण करुणामय शरणं करवाणि तावकौ चरणौ इति षट्पदी मदीये वदन सरोजे सदा वसतु। एवमेव सर्वेषां जीवनं सिद्ध्यतु। सर्वोऽपि देशः एकेन लक्ष्येण प्रेरितः भवतु। एवं पद्मपुराणस्य अत्यन्तम् उत्तमः बोधः। पद्मपुराणस्य व्याख्यानार्थं तत्र महान् श्रमः आवश्यकः, ततश्च समयः अपि आवश्यकः। यथामति अद्य मया अस्मिन् सन्दर्भे प्रयत्नः कृतः। अन्ते यदि वयं पश्यामः तर्हि अन्ते एवम् अत्र बोधः दृश्यते। रजस्तमो गुणोद्रिक्तौ विधीशानौ सुरोत्तमौ शप्तौ मया न पूज्यौ तौ विप्राणां ऋषिसत्तमाः अब्रह्मण्यत्वमापन्नः गर्हितं रूपमास्थितः सप्तः कैलासशिखरे शङ्करस्तमसावृतः शुद्धसत्त्वमयो विष्णुः कल्याणगुणसागरः नारायणः परं ब्रह्म विप्राणां दैवतं हरिः ब्रह्मण्यः श्रीपतिः विष्णुः वासुदेवः जनार्दनः ब्रह्मण्यः पुण्डरीकाक्षः गोविन्दः हरिः अच्युतः स एव पूज्यः विप्राणां नेतरः पुरुषर्षभः स्मरणादेव कृष्णस्य विमुक्तिः पापनाम् अपि तस्य पादोदकं सेव्यं भुक्तोच्छिष्टं च पावनं स्वर्गापवर्गदन्द्रूणां ब्राह्मणानां विशेषतः विष्णोर्निवेदितं नित्यं देवेभ्यो जुहुयाद्धविः इत्यादि प्रतिपाद्य अन्ते ऋषयः सर्वं श्रुत्वा वदन्ति, भवद्भिः यत् बोधितं तमेव सर्वयज्ञानां भोक्तारं परमेश्वरं ज्ञात्वा वै जुहुयात् अद्यात् जपेद्वै सततं द्विजाः। अतः भगवन् संशयच्छेत्ता त्वमेव द्विजसत्तम त्वं वै लोके गतिः ब्रह्मन् त्वमेव परमागतिः त्वमेव परमो धर्मः त्वमेव परमं तपः त्वत्प्रसादाद्वयं विप्राः भविष्यामो हि नान्यथा इति ते स्वकीयं चरितार्थतां कथयन्ति। यथा गीतायां तमेव शरणं गच्छ तदेव वाक्यम् अत्रापि अन्ते दृश्यते। त्राता च सर्वलोकानां वत्सलः गुणसागरः सर्वेषामपि देवानां पिता माता जनार्दनः तमेव शरणं गच्छ यदीच्छसि परं पदम्। सर्वलोकानां त्राता वत्सलः गुणसागरः सः जनार्दनः सर्वेषां माता सर्वेषां पिता, अतः
यदि परम पदम इच्छसि तर्हि तम एव शरणं गच्छ। एवं प्रकारेण अन्तिमः आदेशः अत्र उपदेशः अत्र दृश्यते। एतत्ते सर्वमाख्यातं पुराणं वेदसंहितं ब्रह्मणा कथितं राजन् मनोः स्वायम्भुवेन्तरे। यस्तु इदं श्रावयेन् नित्यं पठेद्वा सुसमाहितः अनन्यभक्तिः श्रीशस्य जायते तस्य सर्वदा। विद्यार्थी लभते विद्यां धर्मार्थी धर्ममाप्नुयात्। मोक्षार्थी लभते मोक्षं कामार्थी लभते सुखम्। द्वादश्यां श्रवणे सूर्यचन्द्रयोर्ग्रहणे अमावास्यां पौर्णमास्यां पठेद् भक्तिसमन्वितः। एवं प्रकारेण सः पाद्मं तत् पञ्चपञ्चाशत् सहस्राणिः पठ्यते तत्पुराणं च यो दद्यात् सुवर्णकमलान्वितम् इत्यादि कथयति। अर्चयित्वा ऋषिकेशं यावज्जीवमतन्द्रितः अन्ते हरिपदं प्राप योगिगम्यं सनातनम् इति उक्त्वा अस्य पुराणस्य समापनमस्ति। यत् मया पुस्तकं लब्धं तद् आधारेण यथामति प्रयतितम्। सः परमात्मा अनेन तृप्तो भवतु इति विद्यातपो योनिः अयोनिर्विष्णुरीडितः वाग्यज्ञेनार्चितो देवः प्रीयतां मे जनार्दनः। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। ओम तत्सत्। सर्वेभ्यः प्रणम्य अहं विरमामि। जयतु भारतं, जयतु संस्कृतम्। ఆచార్యేభ్యః భూరిషః ధన్యవాదాः. ఇంతవరకు మన ఆచార్యుల వారు సంస్కృతంలో పద్మపురాణాన్ని గురించి ప్రసంగించారు. చాలా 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 గంభీరంగా, లోతుగా, విపులంగా వారు ఈ విషయాన్ని మన ముందుంచడం నిజంగా చాలా చాలా ఆనందకరం. వారే దానికి న్యాయాన్ని చేకూర్చగలరు. ఇప్పుడు అనిపిస్తుంది అసలు అన్ని పురాణాలు వీరి చేతి చెప్పిస్తే బాగుండేమో అనిపిస్తుంది. అంత హృదయంగా, చాలా ఉపయోగపడే విధంగా వారు మన ముందుంచడం మన భాగ్యం. దీంట్లో सत्यं यदि यदि तेषां कृते समयः भवति तर्हि 18 पुराणानि एतेषां मुखारविन्दात् यदि शृणुमः सम्यक् भवति. సత్యం సార్, సత్యం. సో మనం ఇలాంటి చక్కటి వ్యాఖ్యానాన్ని ఈరోజు వినడం మన అదృష్టం. తర్వాత ఏ ఆచార్యుల పవిత్ర స్మరణలో ఈ వ్యాఖ్యానమాల ఆయోజింపబడిందో వారు కూడా చాలా సంతోషిస్తారు దివ్యాత్మ రూపంలో అని కూడా నా సుదృఢ భావన. చాలా చక్కగా వివరించారు ఆచార్యుల వారు. అసలు యాక్చువల్గా పద్మపురాణం మనం అనుకుంటే అంత వివరంగా మనకి తెలియదు కూడా. చాలా మంది పద్మపురాణం అంటే మామూలు చాలా గంభీరంగా తెలియదు. కానీ వాళ్ళకు జనరల్ గాని భాగవత పురాణం, విష్ణు పురాణం వదిలేస్తే గరుడ పురాణం కొద్దిగా తెలుసు. ఇంకంతే, పురాణాలంటే 2-3 అంతే మిగతా మనకి అంత తెలియదు. అవునండి. కానీ పద్మపురాణంలోనే అన్ని ఉన్నాయంటే నిజంగా చూడండి, మొత్తం పురాణాలు అన్ని కలిపి ఉన్నట్టుగా ఉన్నాయి ఏకంగా పద్మపురాణం. చూడండి అసలు విష్ణు సహస్రనామం దాంట్లో కూడా విడిగా ఉందని. సో ఇవన్నీ చాలా సూక్ష్మంగా మన ముందు ఉంచారు గురువు గారు. అది అన్ని శాస్త్రాలు తెలియడంలో ఉన్న ఒక గొప్ప లాభం. కాబట్టి శతశః ధన్యవాదాలు సమర్పించుకుంటూ ఈ కార్యక్రమంలో మీరందరూ చాలా ఉత్సాహంగా పాల్పంచుకొని
మా మా ఉత్సాహాన్ని ఇంకా పెంపొందింపజేసినందుకు మీకు కూడా ధన్యవాదాలు తెలుపుకుంటాము. ఎవరైనా ఇది ఏమైనా చాలా అదృష్టవంతులం వినడానికి ఆచార్యుల వారి ద్వారా పద్మ పురాణంలో ఎన్ని విశేషాలు ఉన్నాయని కూడా మాకు తెలియదు, కానీ చాలా సంతోషం. జోషి గారు, ఎవరైనా అంటే ఏమైనా తెలుసుకోవాలి అని అంటే ఒక 2 నిమిషాలు సార్. ఎవరైనా ఏమైనా తెలుసుకోవాలనుకుంటే గురుగారిని అడగచ్చండి. మీ దీనికి సంకల్పమే చాలా గొప్పగా ఉంది. మా అందరి అదృష్టం అది. మీ సంకల్పం ఇది చెప్పించటం, ఇట్లాంటి ప్రోగ్రాం పెట్టడమే చాలా అద్భుతంగా ఉంది. ధన్యవాదాలు. గురువు గారు దానికి పద్మ పురాణం అని ఎందుకు పేరు వచ్చిందో ఒక మాట చెప్పేస్తే మనందరికి కొంచెం ఉత్సాహం శాంతిస్తుందని. तत्र पुराणस्य आरम्भे एव सः विषयः लघुतया प्रतिपादितः अस्ति। ततः एव अस्माभिः ज्ञातव्यम्। अत्र किमुक्तं सर? लौकिकं यत् पद्म तदाधारेण इति न दृश्यते, अपि तु अत्र ये विषयाः सन्ति, प्रतिपादिताः अंशाः सन्ति, यत् ज्ञानं विज्ञानं धर्माः अत्र वर्णिताः सन्ति, एते सर्वे पद्मदलसङ्काशाः। ज्ञानमेव पद्मम्, अयं भावः मया अत्र अनुलक्षितः। अहं मन्ये मुख्यम् इदमेव अस्य पद्मपुराणम् इति नाम्नि तात्पर्यम्। इतोपि कोऽपि विशेषः अस्ति चेत् सूक्ष्मतया अभ्यासः आवश्यकः। महान् ग्रन्थः केवलं 10-15 दिनात्मकः पूर्व एव सूचना। प्रथमवारमेव, इतः पूर्वं लघुतया कुत्रचित् केचित् अध्यायाः पठिताः, किञ्च इदानीमपि लघुतया एव, यतोहि अन्यकार्येषु व्यग्रता अपि भवति। यदि प्रतिनित्यं 5-6 घण्टा कालः तदर्थं दीयते, तथा यदि मासपर्यन्तं वा अध्ययनं भवति, तर्हि तदनन्तरं स्पष्टतया इदमित्थम् इति वक्तुं प्रभवामः। तावत्पर्यन्तं तु केवलं साहसमेव इति अहमपि जानामि। तथापि केवलं अनेन निमित्तेन वा महर्षेः व्यासस्य कार्यं कीदृशं कियदस्ति इति अवकाशः अस्माभिः लब्धः। संस्कृतपरिषदः एवं यः सङ्कल्पः, तेन मादृशाः नैके पण्डिताः संस्कृतपरिषज्जनाश्च अनेन लाभान्विताः अवश्यं भवन्ति। अस्माकम् अध्ययन क्रमे पुराणानां गणनमेव वयं न कुर्मः। पुराणविद्या इत्युक्तौ केवलं महिलानां वा वृद्धानां वा देवालयेषु सायङ्काले श्रवणार्थं मनोरञ्जनार्थम् एवं प्रकारेण यत् चिन्तनमस्ति, तस्य अपगमनं बहु आवश्यकमस्ति। तदर्थं मया आदौ प्रतिपादितं, यतोहि धर्मशास्त्रे स्पष्टतया कालांशरूपेण निर्देशः अस्ति। अस्मिन् यथा सन्ध्यावन्दनविषये वयं श्रद्धां कुर्मः, किमर्थं? तर्हि सन्ध्याकालः निर्दिष्टः अस्ति, तस्मिन् काले भगवद् अनुष्ठानम् आराधनं कर्तव्यं। तथा पुराणानां विषये अपि निर्देशे सत्त्वेपि ततः निवृत्तिः या सञ्जाता समाजे, सा अत्यन्तं खेदाय अस्ति। तत्र च मुख्यं नाम अनतिदूरकालात् यदि वयं मुख्यं कारणं पश्यामः, तर्हि दूरदर्शनं। यदा प्रभृति दूरदर्शनं टीवी इति आगतं, तदा प्रभृति
पुराणश्रवणम् इति धर्मः अपगतम्। आङ्ग्लविद्या प्रवेशः एतदपि महत्कारणमेव। पुनः जीवने अस्थिरता, वयं वदामः खलु शस्त्रेण रक्षिते राष्ट्रे शास्त्ररक्षा प्रवर्तते। यदा राष्ट्रम् अरक्षितं भवति तदा पुराणानामपि अश्रद्धा ततश्च दूरे अपसारणं जायते। नाम प्राधान्यता न्यूना जाता। पुराणानां विषये, पुराणविद्याविषये या प्राथमिकता, या प्रधानता, तस्याः पुनः जागरणम् अनेन निमित्तेन यदि भविष्यति तर्हि सः उत्तमो लाभः इति अहं मन्ये। अस्तु, धन्यवादः। ధన్యవాదాలు ఆచార్య. ఇంతకుముందు మహోదయులు చెప్పిన రీతిగా దాదాపుగా ఈ కార్యక్రమం నిర్వహించిన అంటే అనుకున్నటువంటి సంకల్పమైనటువంటి 15 రోజుల క్రితమే వారికి సూచించడం జరిగింది. సమనంతరమేవ వారు అంగీకరించడం. ఎందుకంటే ఆ మహాపురాణాలన్నింటిలోకెల్లా మొదటి పురాణం స్కందం అయితే, అంటే అతిపెద్ద పురాణం 75,000 శ్లోకాలు కలిగినటువంటి స్కంద పురాణం అయితే, 55,000 శ్లోకాలు కలిగినటువంటి పద్మపురాణం తర్వాత రెండవ మహాపురాణం, అది విస్తృతమైనటువంటి పురాణం. కాబట్టి అంత విస్తృతమైనటువంటి పురాణం అయినప్పటికీ కూడా పంచఖండాల్లో ఉన్నటువంటి 55,000 శ్లోకాలతో కూడుకున్నటువంటి పద్మపురాణాన్ని అనేకమైనటువంటి విషయాలు, అంటే అనతి కాలంలో, గంటన్నర కాలంలో చెబితే ఒక ఆఖ్యానం కూడా కాదండి మామూలుగా అయితే, అట్లా కొన్ని ఆఖ్యానాలు, ఉపాఖ్యానాలు, కథలు, అనేకమైనటువంటి విషయాలు దీంట్లో ఉన్నాయి. అయినా కూడా ఒక నిర్దేశం మనకందరికీ కూడా వారు చూపించారు. కాబట్టి దీని ప్రకారంగా మళ్ళీ అంటే ఇంకా శ్రద్ధతోటి ఆ గ్రంథాన్ని తెప్పించుకొని పఠనం చేయడము, తర్వాత అంటే ముందు బాబుగా 18 పురాణ దర్శనం చేసిన వారు కూడా చాలా అరుదు అని చెప్పొచ్చండి. ఎందుకంటే ఇందాక నిదేశకులు చెప్పినట్టుగా ఎక్కడ చూడండి అంటే భాగవతం అది కృష్ణకథ ప్రాధాన్యం కలిగినప్పటికీ అయినది కావడం వల్ల అంత ప్రసిద్ధి అయినప్పటికీ కూడా వీటిల్లో కూడా అనేకమైనటువంటి విషయాలు, అనేకమైనటువంటి నిగూఢ రహస్యాలు కలిగినటువంటి పురాణాలు ఎన్నో ఉన్నాయి. కాబట్టి గురువు గారి సంకల్పం ప్రకారంగా మరి అందరి అంటే అన్ని పురాణాలను అందరూ చదివేటువంటి విధానంలో వీటికి పురాణ దానం కూడా, చాలా దానానికి కూడా ప్రశస్తి మత్స్య పురాణంలో విశేషంగా చెప్పబడిందండి. ప్రత్యేకమైనటువంటి పురాణం, ఒక్కొక్క మాసంలో ఒక్కొక్క పురాణాన్ని దానం చేయాలి అనేటువంటి ఒక విషయంగా కూడా దానికి కూడా చాలా ప్రశస్తి మనకు చెప్పడం జరిగింది. కాబట్టి ఇలాంటి అద్భుతమైనటువంటి వ్యాఖ్యానాన్ని అందించినందుకు నరేంద్ర కాప్రే గురువు గారికి హృదయపూర్వకమైనటువంటి ధన్యవాదాలను సమర్పిస్తున్నాను. అదేవిధంగా ఇంతకాలం సభలో ఉపస్థితులైనటువంటి పెద్దలందరికీ కూడా హృదయపూర్వకమైనటువంటి ధన్యవాదాలను సమర్పిస్తున్నాను. నీలకంఠం గారికి, తర్వాత విశాలాక్షి మేడం గారికి, అందరికీ కూడా హృదయపూర్వకమైనటువంటి ధన్యవాదాలు సమర్పిస్తున్నాను. రేపు సముద్రాల వెంకట రంగరామానుజాచార్య గారి ఉపన్యాసము ఉండేదండి. కొద్దిగా వారి అనివార్య కారణాల వల్ల అది ఫిబ్రవరి 1వ తారీఖు వారాహ పురాణం ఉండేది. మళ్ళీ 23వ తారీఖు మార్కండేయ పురాణం 11 గంటలకు ప్రొఫెసర్ పి శశిరేఖ గారి వ్యాఖ్యానం ఉంటుంది. కాబట్టి రేపటి వ్యాఖ్యానము మళ్ళీ 1వ తారీఖు, ఫిబ్రవరి 1వ తారీఖు దాన్ని కొద్దిగా మార్చడం జరిగిందండి. మళ్ళీ ఎల్లుండి యథాకాలంలో కలుసుకుందామండి. శాంతివంతంతో సభను సమాప్తం చేద్దాం. సర్వే నమస్కారం అండి. నమస్కారం మేడం, మాట్లాడతారు. బ్రహ్మశ్రీ నరేంద్ర కాప్రే వర్యులకు అనేక కృతజ్ఞతలు, నమస్కారం అండి. అంటే నాకు ఇప్పుడు అనిపిస్తోంది, పద్మపురాణంలో ఉన్న ఆ పంచఖండాలే పంచదళాలుగా అది జ్ఞానాన్ని అంటే పద్మము అంటే వికసనత్వము, సుగంధత్వం, సహజ సుగంధత్వం అంటే అది ఎప్పుడూ జ్ఞానమే కనుక ఆ జ్ఞానం యొక్క విస్తారము అని వారు చెప్పారు కదా. అలాగే ఎన్ని సహస్ర దళాలు, ఇప్పుడు 5 దళాలే 5 విభక్తమవుతూ అనేకమైన అసంఖ్యాకమైన దళాలుగా విస్తరించబడ్డాయి అని కూడా అనుకోవచ్చేమో అని. అంటే పద్మపురాణే పంచఖండాహ, ఆ పంచఖండాహ ఏవో పంచదళాహ, ఆ పంచదళాలు పంచ అని అలా విస్తృతమవుతూ అనేక
అనంతమైన దళములుగా మనకి జ్ఞానాన్ని అందించాయేమో అని అనిపిస్తుంది. పద్మపురాణ అనగానే పద్మము అనగానే అందులో బ్రహ్మదేవుడు, ఆ పద్మము యొక్క అంటే విష్ణుమూర్తి యొక్క నాభి కమలంలో కదా పద్మం, కనుక శ్రీ మహావిష్ణువు, కనుక విష్ణుమూర్తి యొక్క బ్రహ్మ చేసిన సృష్టి యొక్క అన్ని వివరాలు కూడా సవిస్తారంగా ఇవ్వబడ్డాయి కదా. అసలు ఇలా సంక్షిప్తంగా పురాణాల గురించి చెప్పేటప్పటికీ ఏ ఏ అంశాలు ఏ పురాణంలో ఉన్నాయో అవగాహన కలుగుతుంది మనందరికీ. దానివల్ల దేని గురించి తెలుసుకోవాలి అనంటే ఆ పురాణాన్ని మనం విస్తారంగా చదవగలుగుతాం కదా. కనుక అందరిలో ఆసక్తిని కలిగించేలా మనకి దాని గురించిన సంక్షిప్త అవగాహన పరమద్భుతంగా కలిగించారు కనుక వారికి అనేక ధన్యవాదాలు, నమస్కారం అండి. నిజంగా ఈ 18 పురాణాలు చెప్పించడానికి ఏర్పాటు చేసినందుకు ఇది చాలా ఆనందంగా ఉంది. అంటే పండితుల సహకారం కూడా అండి, వారి అడిగిన వెంటనే అంగీకరించడం, తర్వాత ఇదంతా కూడా మనము అప్పుడు అనుకున్నాం కదా 18 పురాణాలని, తర్వాత వేద సూక్తాలని అన్ని పండితులతో చెప్పించగలిగితే బాగుంటుంది అని అనుకున్నాం కదా. నీలకంఠ మహోదయులు, పెన్నా మధుసూదన్ మహోదయులు అందరూ కూడా దాని కార్యరూపంలోకి అనతి కాలంలో తీసుకొచ్చినందుకు మహదానందం. పరమాత్మ అనుగ్రహం, అమ్మవారి కృపా కటాక్షం. ధన్యవాదాలండి. ధన్యవాదాలు. సర్వే భవంతు సుఖినః, సర్వే సంతు నిరామయాః, సర్వే భద్రాణి పశ్యంతు, మా కశ్చిత్ దుఃఖభాగ్ భవేత్. ఓం శాంతి శాంతి శాంతి. నమస్తే. ధన్యవాదాలు మహోదయ. నమస్తే. ధన్యవాదాలు మహోదయ్. ధన్యవాదాలు మహోదయ.